दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु महिजं मा ॐ विष्णोरराटमसि विष्णोः स्नप्तेस्तो स्योरसि विष्णो द्रोसि वैष्णवमसि विष्णवे त्वाग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशो देवता। एक घंटा आधा घंटा देवता चन्द्रमा देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवस्समां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलाय नमो बलविघ्नाय नमः बलवाय नमः बलप्रथनाय नमः सर्वभूतन्मनाय नमो मनोन्मनाय नमः। अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यो सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यो। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ईशाना सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा अस्तु मे सदा शिवोम्। ॐ शिवो नामाशिवादिष्टे नमस्ते अस्तु मामाहि गुंसेः निवर्तयाम्यायुखेनाद्याय प्रजननाय राय स्वोखाय सुप्रजास्वाय सुवीर्याय। ॐ विश्वानि देव सवितदुरितानि परासुवाजद्भद्रां तन्न।